श्रीशारदे चारुरूपे ऋष्यशृङ्गाचलस्ते भजे मातरं त्वां तुङ्गानदी पुण्यतीरे तापसानन्दपोरे तपोरातिचोरे नित्यं वसन्तीं ज्वलन्तीं सर्वविद्यादिधात्रीं विरिञ्चस्य पत्नीं श्रीशारदे चारुरूपे श्रीशङ्करस्थापितां त्वां शान्तिदान्त्यादिसम्पूर्णसन्न्यासिवन्द्यां सर्वार्थदात्रीं सवित्रीं देशिकेन्द्रस्वरूपेण सर्वत्र यान्तीं श्रीशारदे चारुरूपे कारुण्यसम्पूर्णनेत्रां शुभ्रवस्त्रां पवित्रां शरश्चन्द्रवक्त्रां सद्रत्नभूषां विचित्रां योगिवृन्दार्पितानन्तबिल्वादिपत्रां श्रीशारदे चारुरूपे श्रीकुङ्कुमालिप्तगात्रीं भक्तिबृन्दार्पितस्वीयकल्याणनेत्रां आविष्कृतानेकशास्त्राम् अब्जसम्भूतसम्बद्धमाङ्गल्यसूत्रां श्रीशारदे चारुरूपे शृङ्गादिवासं प्रणम्य नादरूपां नमद्राजराजादिदेवां राज्यादिदानैकदीक्षां वेदवेदान्तसन्दायि कारुण्यवीक्षां श्रीशारदे चारुरूपे अन्तर्मुखाराध्य देवीं भक्तसम्बोधितां नाय गम्भीरभावां नित्यं कृतानेकसेवां त्याजिताज्ञानसम्भूतजीवात्मभेदां श्रीशारदे चारुरूपे शुद्धस्वभावैरुपास्यां ऋष्यशृङ्गाद्रिपीठस्थसन्न्यासिवश्यां विद्यार्थिलोकेन वन्द्यां विष्णुरुद्रादिमान्यां सुपुण्यैकलभ्यां श्रीशारदे चारुरूपे लोकौघरक्षैकदीक्षाम् अक्षमालादिहस्तां यतीन्द्रादिपक्षाम् अक्षय्यलक्ष्मीकटाक्षां दृष्टमात्रेण तापादिसंहारदक्षां श्रीशारदे चारुरूपे भक्त्या कृतस्तोत्ररत्नं दीपितानन्तरामेण विद्यादिसिद्ध्यै श्रीशारदातोषमूलं भक्तियुक्तिः पठेद्यो लभेतैव सर्वं श्रीशारदे चारुरूपे ऋष्यशृङ्गाचलस्ते भजे मातरं त्वां श्रीशारदे चारुरूपे।